मातर्नमामि कमले कमलायताक्षि श्रीविश्वहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्वं श्रीरूपेन्द्रसदने मदनैकमातः ज्योत्स्नासि चन्द्रमसि चन्द्रमनोहरास्ये सूर्ये प्रभासि च जगत्त्रितये प्रभासि लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्वं जातवेदसि सदा दहनात्मशक्तिः वेधास्त्वया जगदिदं विविधं विबध्यात् विश्वम्भरोऽपि बिभ्रयादखिलं भवत्या लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्वत्यक्तमेतदमले हरते हरोऽपि त्वं पासि हंसि विदधासि परावरासि ईड्यो बभूव हरिरप्यमले त्वदाप्त्या लक्ष्मी प्रसीद सततं नमतां शरण्ये। शूरः स एव स गुणे स बुधः स धन्यो मान्यः स एव कुलशीलकलाकलापैः एकः शुचे स हि पुमान् सकलेऽपि लोके यत्रापतेत्तव शुभे करुणाकटाक्षः। यस्मिन् वसे क्षणमहो पुरुषे गजेष्वेष त्रैणे त्रिणे सरसि देवकुले गृहिण्ये रत्ने पतिस्त्रीणि पशौ शयने धराया सश्रीकमेव सकले तदिहास्ति नान्यत्। त्वत्स्पृष्टमेव सकलं शुचितां लभेत त्वत्यक्तमेव सकलं त्वशुचिह लक्ष्मी त्वन्नाम यत्र च सुमङ्गलमेव तत्र श्रीविष्णुपत्निकमले कमलालयेऽपि लक्ष्मीं श्रियं च कमलां कमलालयां च पद्मां रमां नलिनयुग्मकरां च मां च क्षीरोदजामृत कुम्भकरामिरां च विष्णुप्रियामिति सदा जपतां क्व दुःखं विष्णुप्रियामिति सदा जपतां क्व दुःखं। भगवत्यै श्री महालक्ष्म्यै नमः। प्रार्थनापूर्वक अनंत कोटि नमस्कारान् समर्पयामि। इह जन्मनि यत् पापं मम जन्मान्तरेषु च निवारय महादेवी लक्ष्मीनारायण प्रिये दामोदरि नमस्तेस्तु नमस्त्रैलोक्यनायके हरिकान्ते नमस्तेस्तु त्राहि मां दुःखसागरात् त्राहि मां दुःखसागरात् त्राहि मां दुःखसागरात्। प्रेम से बोलिए माता लक्ष्मी की जय। नमः पार्वती पते हर हर महादेव। अनेन यथा उपचारैः अर्चनेन भगवती महालक्ष्मी प्रीयतां नमः। यत्कृतं तत्सर्वं महालक्ष्म्यार्पणमस्तु। प्रेम से बोलिए माता लक्ष्मी की जय। बाबा विश्वनाथ की जय। माता अन्नपूर्णा की जय। गंगा मैया की जय। काल भैरव भगवान की जय। महामृत्युंजय भगवान की जय। संकट मोचन हनुमान जी महाराज की जय। कुष्मांडा मैया की जय। राम दरबार की जय। राधा श्याम राधे श्याम की जय। नमः पार्वती पते हर हर महादेव।